श्री गुरुभ्यो नमः हरि ओम श्री गणेशाय नमः श्री मात्रे नमः ओम कल्याण्यै नमः श्रीमद्देवी भागवत महापुराण मूलपारायणम स्कंदम 4 अध्यायम 10 பிருகு முனிவர் சாபம் முதல் பாகம். ओम नमः चंडिकायै जनमे जयोवाच संदेहोऽयं महानत्र पाराशर्य कदा नखे नरनारायणौ शान्तौ वैष्णवांशौ तपोधनौ तीर्थाश्रयौ सत्यवुक्तौ वन्याशनपरौ तदा धर्मपुत्रो महात्मानौ तापसौ सत्यसंस्थितौ कदं रागसमायुक्तौ जातौ युद्धे परस्परं संग्रामं चक्रतु कस्मात् त्यक्त्वा तपि मनुत्तमां प्रह्लादेन समं पूर्णं दिव्यवर्षशतं किल हित्वा शान्तिशुकं युद्धं कृतवन्तौ कथं मुनि. कथं तौ चक्रतुर्युद्धं प्रह्लादेन समं मुनि कथयस्व महाभाग कारणं विग्रहस्व वै युद्धबुद्धि कथं जाता तयोश्च तद्विरक्तयोः तदाविधं तपस्तप्तं ताप्याञ्चक्केन हेतुना मोहार्थं सुखभोगार्थं स्वर्गार्थं वा परन्तप कृतमत्युत्कटं ताभ्यां तपस्सर्वफलप्रदं मुनिभ्यां शान्तसिद्धाभ्यां प्राप्तं किं फलमद्भुतं तपसा पीडितो देहः संग्रामेण पुनः पुनः दिव्यवर्षशतं पूर्णं रमेण परिपीडितो न राज्यार्थे धने वापि न धारेषु गृहेषु च किमर्थं तु कृतं युद्धम्. दुःखदं सर्वथा देहे जानन् धर्मं सनातनं सुबुद्धि सुखदानीह कर्माणि कुरुते तदा न दुःखतनतानि धर्मज्ञ स्थितिरेषा सनातने धर्मपुत्रो हरेरंशौ सर्वज्ञौ सर्वभूषितौ कृतवन्तौ कथं युद्धं दुःखं धर्मविनाशकं त्यक्त्वा तपसमाधीतं सुखाराममहत्फलं संयुगं दारुणं कृष्ण नैव मूर्खोऽपि वाञ्छति घृतो मया ययातिस्थो च्युत स्वर्गान् महीपतिः अहङ्कारभवात् पापात् पातितः पृथिवीतले यज्ञकृद्धानकर्ता च धार्मिकपृथिवीपतिः शब्दोच्चारणमात्रेण पातितो वज्रपाणिना किं फलं तस्य युद्धस्य मुने पुण्यविनाशनं. व्यासोवाच राजन् संसारमूलं हि त्रिविधः परिकीर्तितः अहङ्कारस्तु सर्वज्ञैः मुनिभिर्धर्मनिश्चये स कथं मुनिना त्यक्तुं योग्यो देहभृता किल कारणेन विना कार्यं न भवेत् देवनिश्चयः तपोदानं तथा यज्ञाः सात्विकात् प्रभवन्ति ते राजसात् वा महाभाग तामसात् कलहस्तथा क्रिया स्वल्पापि राजेन्द्र नाहंकारं विना क्वचित् शुभावाप्यशुभावापि प्रभवत्यपि निश्चयः अहंकारात् बन्धकारे नान्योऽस्ति जगति तले येनेदं रचितं विश्वं कथं तत्र अन्येषां चैव का वार्ता मुनीनां वसुधाधिप अहङ्कारवृतं विश्वं प्रमदितं चराचरं पुनर्जन्म पुनर्मृत्युः सर्वं कर्मवशानुगं देवतिर्यं मनुष्याणां संसारेऽस्मिन् महीपते रताङ्गवद सर्वार्थं प्रमणं सर्वदा स्मृतं विष्णोरभ्यवताराणां संख्यां जानाति कप्पुमान् विततेऽस्मिंस्तु संसारे उत्तमादमयोनिषु नारायणो हरिसाक्षान् मात्स्यं वपुरुपाश्रितः कामठं सौकरं चैव नरसिंहं च वामनं युगे युगे जगन्नाथो वासुदेवो जनार्दनः अवतारान् संख्यातान् करोति विधियन्त्रितः वैवस्वते महाराज मन्वन्तरे अवतारान् वै चक्रे तान् शृणु तत्त्वतः भृगुशाभान् महाराज विष्णुदेव वरप्रभुः अवताराननेकांस्तु कृतवान् अखिलेश्वरः राजोवाच सन्देहोऽयं महाभाग हृदये मम जायते भृगुणा भगवान् विष्णुः कथं शब्दपितामह हरिणा च मुने तस्य विप्रियं किं कृतं मुने यद्रोषात् भृगुणा शब्दो विष्णुदेव नमस्कृतः व्यासोवाच शृणु राजन् प्रवक्ष्य
वक्ष्यामि भृगोशापस्य कारणं पुरा कश्यपदायादो हिरण्यकशिपुर्नृपः यदा तदा सुरैः सार्धं कृतं संख्यं परस्परं कृते संख्ये जगत्सर्वं व्याकुलं समजायत हृते तस्मै देवान् स पीडयामास प्रह्लाद शत्रुकर्षणः संक्रामो ह्यभवद्घोरः शक्र प्रह्लादयोस्तदा पूर्णं वर्षशतं राजल्लोकविस्मयकारकं देवर्युद्धं कृतं चोग्रं प्रह्लादस्तु पराजितः निर्वेदं परमं प्राप्तो ज्ञात्वा धर्मं सनातनं विरोचनसुतं राज्ये प्रतिष्ठाप्य बलिं नृप जगामस तपस्तप्तुं पर्वते गन्धमादने प्राप्य राज्यं बलिश्रीमान् सुरैर्वरं चकारः यतः परस्परं युद्धं जातं परमदारुणं ततः सुरैर्जिता दैत्या इन्द्रेणामित तेजसा विष्णुना च सहायेन राज्यभ्रष्टा कृता नृप ततः पराजिता दैत्या किं त्वं न कुरुषे ब्रह्मन् साहाय्य न प्रतापवान् स्थातुं न शक्नुमो ह्यत्र प्रविशामो रसातलं यदि त्वं न सहायोऽसि त्रातुं मन्त्रविदुत्तम व्यासोवाच इत्युक्तसो ब्रवीद् दैत्यान् काव्यकारुणिको मुनिः मा बैष्टधारयिष्यामि तेजसा स्वेन भोसुराः मन्त्रैस्तदौषधिभिश्च साहाय्यं व सदैव हि करिष्यामि कृतोत्साहः भवन्तु विगतज्वराः व्यासोवाच ततस्ते निर्भया जाता दैत्या काव्यस्य संश्रयात् देवैः श्रुतस्तु वृद्धान्तः सर्वैषारमुखात् किल तत्र सम्मन्त्रयत्ते देवाः चक्रेण च परस्परं मन्त्रं चक्रुषु संविघ्ना प्रसह्य हत्वा शिष्टांस्तु पातालं प्रापयामहे दैत्यान् जग्मुस्ततो देवाः संसृष्टा शस्त्रबाणयः जग्मुस्तान् विष्णुसहिता दानवान् हरिणोदिताः वद्यमानास्तु ते दैत्याः चन्द्रस्ताभयपीडिताः काव्यस्य शरणं जग्मु रक्ष रक्षेति चाब्रुवन्तान् शुक्रपीडितान् दृष्ट्वा देवै दैत्यान् महाबलान् मा बैष्टेति वचस्प्राह मन्त्रौषधि बला विभुः दृष्ट्वा काव्यं सुरा सर्वे त्यक्त्वा तान् प्रययोक्किलः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां चतुर्थस्कन्धे भृगुशापकारणवर्णनं नाम दशमोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।